Please like, share and comment. Like to show your support. Comment below. We would love to hear your thoughts. Share this video with friends who might enjoy it too. Subscribe and turn on notifications so you never miss an update. Your support means a lot for us. Thank you. इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः गणेश हेगडे। आदौ मुख्यवार्ताः। केन्द्रेण विपणन ऋतोः 20-25-20-26 कृते असंस्कृत जूट इत्यस्य न्यूनतम समर्थन मूल्ये 15,300 रूप्यकाणां वृद्धिः कृता। प्रधानमन्त्री श्री नरेन्द्र मोदी उक्तवान् यत् बेटी बचाओ बेटी पढ़ाओ इति अभियानेन लैंगिक पक्षपातं दूरीकर्तुं महत्वपूर्णं वातावरणं निर्मितम्। अथेदम् अभियानं बालिका सशक्तीकरणाय एकम् उत्तमं सोपानमस्ति। उत्तरप्रदेशस्य राज्य मन्त्रिमण्डलस्य संगोष्ठी अद्य प्रयागराजे सुसम्पन्ना। मन्त्रिमण्डलेन राज्यस्य प्रगतेः अथ लोककल्याणस्य महत्वपूर्ण निर्णयाः कृताः। अपि च भारत इंग्लैंड दलयोः मध्ये 20-20 क्रिकेट स्पर्धा अद्य सायं 7:00 कोलकाता नगरस्य ईडन गार्डन क्रीडाङ्गणे भविष्यति। अथ वार्ताः विस्तरेण। विपणन ऋतोः 25-26 कृते असंस्कृत जूट इत्यस्य न्यूनतम समर्थन मूल्यं वर्धयितुं सर्वकारेण निर्णयः कृतः अस्ति। अद्य नवदिल्ली नगरे मन्त्रिमण्डल निर्णयानां विषये वार्ताहरान् ज्ञापयन् केन्द्रीय वाणिज्य उद्योग मन्त्री पीयूष गोयलः अवदत् यत् असंस्कृत जूट इत्यस्य कृते 5,600,500 रूप्यकाणि एमएसपी इति न्यूनतम समर्थन मूल्यं प्रदत्तं भविष्यति। सः अवदत् यत् अनेन 40 लक्षं परिवाराः साहाय्यं प्राप्नुवन्ति। इस वर्ष 2025-26 के सीजन के लिए रॉ जूट की एमएसपी लगभग 6% बढ़ाई गई है। अब वो 5,650 रुपए प्रति क्विंटल रहेगी, जो लागत मूल्य से लगभग 67% ज्यादा है। मन्त्री सूचितवान् यत् केन्द्रीय मन्त्रिमण्डलेन राष्ट्रिय स्वास्थ्य मिशनस्य अन्तर्गतं प्राप्तस्य प्रगतेः समीक्षा अपि कृता। प्रधानमन्त्री श्री नरेन्द्र मोदी उक्तवान् यत् बेटी बचाओ बेटी पढ़ाओ इत्यभियानं परिवर्तनकारी जनसञ्चालितम् उपक्रमं च जातम्। एवं सर्वेऽपि जनाः अस्मिन् अभियाने सहभागितां दर्शितवन्तः। आन्दोलनस्य 10 वर्षपूर्तौ प्रधानमन्त्रिणा सञ्जालीय माध्यम सन्देशे उक्तं यत् बेटी बचाओ बेटी पढ़ाओ इति अभियानेन लैंगिक पक्षपातं दूरीकर्तुं महत्वपूर्णं वातावरणं निर्मितम्। तथा च बालिकायाः शिक्षायाः उपलब्धिः तस्याः स्वप्नानां लक्ष्यानां च प्राप्त्यर्थम् अवसराणां निर्माणे समीचीन वातावरणस्य प्रकल्पः कृतः। प्रधानमन्त्री श्री नरेन्द्र मोदी सबलम् उक्तवान् यत् ऐतिहासिक दृष्ट्या न्यून बाल लिंगानुपात युक्तेषु मण्डलेषु महत्वपूर्ण परिष्कारः विदितः। सः अस्मिन् कार्ये समर्पित जनेभ्यः विविध सामुदायिक सेवा संस्थाभ्यश्च धन्यवादं समर्पितवान्। प्रधानमन्त्री आग्रहं कृतवान् यत् सर्वेऽपि जनाः पुत्रीणाम् अधिकाराणां रक्षणं निरन्तरं कुर्वन्तु, तेषां शिक्षां सुनिश्चितीकुर्वन्तु, एतादृश समाजस्य निर्माणं कुर्वन्तु यत्र ताः पुत्र्यः भेदभावं विना समृद्धिं प्राप्तुं शक्नुवन्ति। दिल्ली विधानसभायाः निर्वाचनस्य कृते प्रचाराभियानानि सजवं प्रवर्तन्ते। प्रधानमन्त्री तथा वरिष्ठ भाजपा नेता श्री नरेन्द्र मोदी, वरिष्ठ कांग्रेस नेता राहुल गांधी, आम आदमी पार्टी दलस्य संस्थापकः अरविन्द केजरीवालः अद्य देहल्यां विभिन्न जनपदेषु प्रचाराभियानेषु भागं भजन्ति। मेरा बूथ सबसे मजबूत इति कार्यक्रमस्य अन्तर्गतं नमो ऐप इत्यस्य माध्यमेन भाजपादल कार्यकर्तॄन् सम्बोधयन् श्री मोदी आरोपं कृतवान् यत् दिल्ल्यां सत्तारूढम् आप दलं निर्वाचने स्वपराजयः भविष्यतीति विज्ञाय प्रतिदिनं नूतन आश्वासनानि यच्छन्ति। श्री मोदी दल कार्यकर्तृभ्यः आग्रहं कृतवान् यत् ते अत्यधिक मतदानस्य सुनिश्चयं कुर्युः तथा च
ते कार्यकर्तारः स्वस्य स्वस्य बूथ स्तरे 50% मतानाम् आधिक्येन विजयं प्राप्तुं लक्ष्यं स्थापयेयुः। दिल्ली में ये जो संगठन की ताकत है, हर बूथ पे 3-3, 4-4 पीढ़ी के कार्यकर्ता है, ये शक्ति इस बार विधानसभा चुनाव में भी भाजपा को प्रचंड विजय दिलाएगी। मुझे विश्वास है अपने अपने बूथ पर आप जो मेहनत कर रहे हैं उसके चलते आप भारी विजय प्राप्त करने ही वाले। श्री मोदी आम आदमी पार्टी तथा कांग्रेस दलयोः उपरि आरोपं कृतवान् यत् ते नेतारः दिल्ल्याः जनानां विश्वासघातं कृतवन्तः। भारतीय नौसेना अस्मिन् वर्षे गणतन्त्रदिवसस्य पथसञ्चलनावसरे कर्तव्यपथे स्वस्य सादम्यभावनोत्साहं प्रदर्शयितुं सर्वविधैः सिद्धा वर्तते। भारतीय नौसेनायाः अनुसारं गणतन्त्रदिवसस्य पथसञ्चलने उपसेनापतेः साहिल अहलुवालिया इत्यस्य नेतृत्वे मार्चिंग दलस्य 48 सदस्याः भागं गृह्णन्ति। अस्मिन् पथसञ्चलने भारतीय नौसेनायाः 6 महिला अग्निवीरसैनिकाः अपि भागं भजिष्यन्ति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। केन्द्रीय रेल मन्त्री अश्विनी वैष्णवः अद्य दावोस नगरे स्विस संघीय रेल प्रतिनिधिमण्डलेन सह मिलितवान्। सत्रे तेषां सुरक्षा प्रौद्योगिकीनाम् अनुरक्षण प्रथानां च विषये विस्तृत चर्चा अभवत्। खाद्य प्रसंस्करण उद्योग मन्त्री चिराग पासवानः अवदत् यत् पेय संस्थया एबी इन्बेव इत्यनया भारतस्य विभिन्नेषु भागेषु $25 कोटि मितस्य धनराशेः निवेशस्य घोषणा कृता वर्तते। दावोस नगरे विश्व आर्थिक मंचस्य वार्षिक समागमस्य समये पासवान महोदयेन पूर्वोक्त पेय संस्थया सह संगोष्ठी कृता। सम्प्रति महाकुंभ सम्बद्धाः वार्ताः श्रूयन्ताम्। महाकुंभोत्सवः उत्तरप्रदेशस्य प्रयागराजे सहर्षोल्लासं प्रचलति। अस्मिन् महोत्सवे राष्ट्रियस्तरस्य खादी प्रदर्शनी सहस्राधिकं पर्यटकानां ध्यानम् आकर्षयति। अन्यत्र उत्तरप्रदेशस्य राज्य मन्त्रिमण्डलस्य एका विशेष संगोष्ठी अद्य प्रयागराजस्य त्रिवेणी संकुल प्रदेशे सम्पन्ना। संगोष्ठ्यां प्रदेशस्य सर्वेपि 54 मन्त्रिणः भागं गृहीतवन्तः। अस्यां संगोष्ठ्यां राज्यस्य प्रगतेः अथ लोककल्याणस्य महत्वपूर्ण निर्णयाः स्वीकृताः। मुख्यमंत्री योगी आदित्यनाथः स्वमन्त्रिपरिषदः सदस्यगणैः सह महाकुम्भोत्सवे त्रिवेणी संगमे पवित्रस्नानं कृतवान्। मन्त्री उक्तवान् यत् एतत् भारते वर्धमानानाम् अवसराणां वैश्विक उद्यमसंस्थानां विश्वासस्य च प्रतीकम् अस्ति। सः इदमपि उक्तवान् यत् निवेशमुद्दिश्य अस्माकं प्रधानमन्त्रिणः श्रीमोदिनः दृष्टिकोणः अतीव स्पष्टः अस्ति अथ तत्सम्बन्धी नीतीनां कारणेन निवेशकेभ्यः प्रोत्साहनमपि प्राप्यते। ध्यातव्यं यत् एतत् खाद्य प्रसंस्करण उद्योगमन्त्री चिराग पासवानः उक्तवान्। कर्नाटकस्य उत्तरकन्नड मण्डलस्य यल्लापुर तालूकु जनपदे मार्ग दुर्घटनायां 10 जनाः मृताः, 16 जनाश्च व्रणिताः। मृताः सवणूरु ग्रामस्थाः इति सूचना प्राप्यते। क्रिकेट क्रीडायां भारत इंग्लैंड दलयोः मध्ये खेल्यमानायां 20-20 क्रिकेट स्पर्धायाः पञ्चक्रीडा श्रृंखलायां प्रथमद्वन्द्वम् अद्य सायं 7 कोलकाता नगरस्य ईडन गार्डन क्रीडाङ्गणे भविष्यति इति वार्ताः।